अथ श्री वराहोपनिषत् श्रीमद्वराहोपनिषत् वेद्याखण्डसुखाकृति त्रिपान्नारायणाख्यं तद् रामचन्द्रपदं भजे। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। अथ ऋभुर्वै महामुनिर्देवमानेन द्वादशवत्सरं तपश्चचार। तदवसाने वराहरूपी भगवान् प्रादुरभूत्। स होवाचोत्तिष्ठोत्तिष्ठ वरं वृणीष्वेति सोदतिष्ठत्। तस्मै नमस्कृत्योवाच भगवन् कामिभिर्यद्यत्कामितं तत्तत्त्वत्सकाशात् स्वप्नेऽपि न याचे। समस्तवेदशास्त्रेतिहासपुराणानि समस्तविद्याजालानि ब्रह्मादयः सुराः सर्वे त्वद्रूपज्ञानान्मुक्तिमाहुः। अतस्त्वद्रूपप्रतिपादिकां ब्रह्मविद्यां ब्रूहीति होवाच। तथेति स होवाच वराहरूपी भगवान् चतुर्विंशतितत्त्वानि केचिदिच्छन्ति वादिनः, केचित् षट्त्रिंशत्तत्त्वानि, केचित् षण्णवतीनि च। तेषां क्रमं प्रवक्ष्यामि सावधानमनाः शृणु। ज्ञानेन्द्रियाणि पञ्चैव श्रोत्रत्वग्लोचनादयः। कर्मेन्द्रियाणि पञ्चैव वाक्पाण्यङ्घ्र्यादयः क्रमात्। प्राणादतस्तु पञ्चैव पञ्चशब्दादयस्तथा। मनोबुद्धिरहङ्कारश्चित्तं चेति चतुष्टयम्। चतुर्विंशतितत्त्वानि तानि ब्रह्मविदो विदुः। एतैस्तत्त्वैः समं पञ्चीकृतभूतानि पञ्च च पृथिव्यापस्तथा तेजो वायुराकाशमेव च। देहत्रयं स्थूलसूक्ष्मकारणानि विदुर्बुधाः। अवस्थात्रितयं चैव जाग्रत्स्वप्नसुषुप्तयः। आहत्य तत्त्वजातानां षट्त्रिंशन्मुनयो विदुः। पूर्वोक्तैस्तत्त्वजातैस्तु समं तत्त्वानि योजयेत्। षड्भावविकृतिश्चास्ति जायते वर्धतेऽपि च। परिणामं क्षयं नाशं षड्भावविकृतिं विदुः। अशना च पिपाशा च शोकमोहौ जरामृतिः। एते षडूर्मयः प्रोक्ताः षट्कोशानथ वच्मिते। त्वच्च रक्तं मांसमेदो मज्जास्थीनि निबोधत। कामक्रोधौ लोभमोहौ मदो मात्सर्यमेव च। एतेरिषड्वा विश्वश्च तैजसः प्राज्ञ एव च। जीवत्रयं सत्त्वरजस्तमांसि च गुणत्रयम्। प्रारब्धागाम्यर्जितानि कर्मत्रयमितीरितं। वचनादानगमन विसर्गानन्दपञ्चकम्। सङ्कल्पोऽध्यवसायश्च अभिमानोऽवधारणा। मुदिता करुणा मैत्री उपेक्षा च चतुष्टयम्। दिग्वातार्कप्रचेतोऽश्वि बह्नीन्द्रोपेन्द्रमृत्युकाः। तथा चन्द्रश्चतुर्वक्त्रो रुद्रः क्षेत्रज्ञ ईश्वरः। आहत्य तत्त्वजातानां षण्णवत्यस्तु कीर्तिताः। पूर्वोक्ततत्त्वजातानां वैलक्षण्यमनामयम्। वराहरूपिणं मां ये
भजन्ति मयि भक्तितः विमुक्ता ज्ञान तत्कार्या जीवन्मुक्ता भवन्ति ते ये षण्णवति तत्त्वज्ञा यत्र कुत्राश्रमे रताः जटी मुंडी शिखी वापि मुच्यते नात्र संशयः इति प्रथमोऽध्यायः। ऋभुर्नाम महायोगी क्रोडरूपं रमापतिं वरिष्ठां ब्रह्मविद्यां त्वामधीः भगवन् मम एवं सस्पृष्टो भगवान् प्राह भक्तार्तिभञ्जनः स्ववर्णाश्रमधर्मेण तपसा गुरुतोषणात् साधनं प्रभवेत् पुंसां वैराग्यादिचतुष्टयम् नित्यानित्यविवेकश्च इहामुत्र विरागता क्षमादिषट्कसम्पत्तिर्मुमुक्षातां समभ्यसेत् एवं जितेन्द्रियो भूत्वा सर्वत्र ममतामतिं विहाय साक्षि चैतन्ये मयि कुर्यादहं मतिं दुर्लभं प्राप्य मानुष्यं तत्रापि नरविग्रहं ब्राह्मण्यं च महाविष्णोर्वेदान्तश्रवणादिना अतिवर्णाश्रमं रूपं सच्चिदानन्दलक्षणं यो न जानाति सो विद्वान् कदा मुक्तो भविष्यति। अहमेव सुखं नान्यदन्यच्चेन्नैव तत्सुखम् अमदर्थं न हि प्रेयो मदर्थं न स्वतः प्रियम् परप्रेमास्पदतया मानभूवमहं सदा भूयासमिति यो द्रष्टा सोऽहं विष्णुर्मुनीश्वर न प्रकाशोऽहमित्युक्तिर्यत्प्रकाशैकवन्दना स्वप्रकाशं तमात्मानमप्रकाशः कथं स्पृशेत् स्वयं भातं निराधारं ये जानन्ति सुनिश्चितं ते हि विज्ञानसम्पन्ना इति मे निश्चिता मतिः। स्वपूर्णात्मातिरेकेण जगज्जीवेश्वरादयः न सन्ति नास्ति माया च तेभ्यश्चाहं विलक्षणः अज्ञानान्धतमो रूपं कर्मधर्मादिलक्षणं स्वयं प्रकाशमात्मानं नैव मां स्पर्ष्टुमर्हति। सर्वसाक्षिणमात्मानं वर्णाश्रमविवर्जितं ब्रह्मरूपतया पश्यन् ब्रह्मैव भवति स्वयं भासमानमिदं सर्वं मानरूपं परं पदम् पश्यन् वेदान्तमानेन सद्य एव विमुच्यते। देहात्मज्ञानवज्ञानं देहात्मज्ञानबाधकम् आत्मन्येव भवेद्यस्य स नेच्छन्नपि मुच्यते। सत्यज्ञानानन्दपूर्णलक्षणं तमसः परं ब्रह्मानन्दं सदा पश्यन् कथं बध्येत कर्मणा। त्रिधामसाक्षिणं सत्यज्ञानानन्दादिलक्षणं त्वमहं शब्दलक्ष्यार्थमसक्तं सर्वदोषतः सर्वगं सच्चिदात्मानं ज्ञानचक्षुर्निरीक्षते अज्ञानचक्षुर्नेक्षेत भास्वन्तं भानुमन्धवत् प्रज्ञानमेव तद्ब्रह्म सत्यप्रज्ञानलक्षणम् एवं ब्रह्मपरिज्ञानादेव मर्त्यो मृतो भवेत् तद्ब्रह्मानन्दमद्वन्द्वं निर्गुणं सत्यचिद्घनं विदित्वा स्वात्मनोरूपं न विभेति कुतश्चन चिन्मात्रं सर्वगं नित्यं सम्पूर्णं सुखमद्वयम् साक्षात् ब्रह्मैव नान्योऽस्तीत्येवं ब्रह्मविदां स्थितिः। अज्ञस्य दुःखौघमयं
यस्यानन्दमयं जगत् अन्धं भुवनमन्धस्य प्रकाशं तु सुचक्षुषाम् अनन्ते सच्चिदानन्दे मयि बाराहरूपिणी स्थिते द्वितीयभावः स्यात् को बन्धः कश्च मुच्यते स्वस्वरूपं तु चिन्मात्रं सर्वदा सर्वदेहिनां नैव देहादिसंघातो घटवद्दृशिगोचरः स्वात्मनोऽन्यदिवाभातं चराचरमिदं जगत् स्वात्ममात्रतया बुद्ध्वा तदस्मीति विभावय स्वस्वरूपं स्वयं भुङ्क्ते नास्ति भोज्यं पृथक् स्वतः अस्ति चेदस्ति तारूपं ब्रह्मैवास्तित्वलक्षणं ब्रह्मविज्ञानसम्पन्नः प्रतीतमखिलं जगत् पश्यन्नपि सदा नैव पश्यति स्वात्मनः पृथक् मत्स्वरूपपरिज्ञानात् कर्मभिर्न सवध्यते यः शरीरेन्द्रियादिभ्यो विहीनं सर्वसाक्षिणं परमार्थैकविज्ञानं सुखात्मानं स्वयं प्रभम् स्वस्वरूपतया सर्वं वेदस्वानुभवे नयः स धीरः स तु विज्ञेयः सोऽहं तत्त्वं रिभो भव अतः प्रपञ्चानुभवः सदा नहि स्वरूपबोधानुभवः सदा खलु इति प्रपश्यन् परिपूर्णवेदनो न बन्धमुक्तो न च बद्ध एव तु स्वस्वरूपानुसन्धानान् नृत्यन्तं सर्वसाक्षिणं मुहूर्तं चिन्तयेन्मां यः सर्वबन्धैः प्रमुच्यते सर्वभूतान्तरस्थाय नित्यमुक्तचिदात्मने प्रत्यक्चैतन्यरूपाय मह्यमेव नमो नमः त्वं वाहमस्मि भगवो देवतेऽहं वै त्वमसि तुभ्यं मह्यमनन्ताय मह्यं तुभ्यं चिदात्मने नमो मह्यं परेशाय नमस्तुभ्यं शिवाय च किं करोमि क्व गच्छामि किं गृह्णामि त्यजामि किम् यन्मया पूरितं विश्वं महाकल्पाम्बुना यथा अन्तःसङ्गं बहिःसङ्गमात्मसङ्गं च यस्त्यजेत् सर्वसङ्गनिवृत्तात्मा स मामेति न संशयः अहिरिव जनयोगं सर्वदा वर्जयेद्यः कुणपमिव सुनारीं त्यक्तु कामो विरागी विषमिव विषयादीन् मन्यमानो दुरन्तान् जगति परमहंसो वासुदेवोऽहमेव इदं सत्यमिदं सत्यं सत्यमेतदिहोच्यते अहं सत्यं परं ब्रह्म मत्तः किञ्चिन्न विद्यते उपसमीपेयो वासो जीवात्मपरमात्मनोः उपवासः स विज्ञेयो न तु कायस्य शोषणम् कायशोषणमात्रेण का तत्र इह विवेकिनां वल्मीकताडनादेव मृतः किं नु महोरगः अस्ति ब्रह्मेति चेद्वेद परोक्षज्ञानमेव तत् अहं ब्रह्मेति चेद्वेद साक्षात्कारः स उच्यते यस्मिन् काले स्वमात्मानं योगी जानाति केवलं तस्मात् कालात् समारभ्य जीवन्मुक्तो भवेदसौ अहं ब्रह्मेति नियतं मोक्षहेतुर्महात्मनां
द्वैपदे बन्धमोक्षाय निर्ममेति ममेति च ममेति वध्यते जन्तुर् निर्ममेति विमुच्यते बाह्यचिन्ता न कर्तव्या तथैवान्तरचिन्तिका सर्वचिन्तां समुत्सृज्य स्वस्थो भव सदारिभो सङ्कल्पमात्रकलनेन जगत्समग्रम् सङ्कल्पमात्रकलने हि जगद्विलासः सङ्कल्पमात्रमिदमुत्सृज निर्विकल्प माश्रित्य मामकपदम् हृदि भावयस्व मच्चिन्तनं मत्कथनम् अन्योन्यं मत्प्रभाषणम् मदेकपरमो भूत्वा कालं नयमहामते चिदिहास्तीति चिन्मात्रमिदं चिन्मयमेव च चित्त्वं चिदहमेते च लोकाश्चिदिति भावय रागं नीरागतां नीत्वा निर्लेपो भव सर्वदा अज्ञानजन्यकर्त्रादि कारकोत्पन्नकर्मणा श्रुत्युत्पन्नात्मविज्ञानप्रदीपो बाध्यते कथम् अनात्मनां परित्यज्य निर्विकारो जगत्स्थितौ एकनिष्ठतयान्तस्थ संविन्मात्रपरो भव घटाकाशमठाकाशौ महाकाशे प्रतिष्ठितौ एवं मयि चिदाकाशे जीवेशौ परिकल्पितौ या च प्रागात्मनो माया तथान्ते च तिरस्कृता ब्रह्मबाधिविरुद्गीता सामायेति विवेकतः माया तत्कार्यविलये नेश्वरत्वं न जीवता ततः शुद्धश्चिदेवाहं व्योमवन्निरुपाधिकः जीवेश्वरादिरूपेण चेतना चेतनात्मकम् ईक्षणादिप्रवेशान्ता सृष्टिरीशेन कल्पिता जागृदादिविमोक्षान्तः संसारो जीवकल्पितः तृणाचिकादियोगान्ता ईश्वरभ्रान्तिमाश्रिताः लोकायतादिसाङ्ख्यान्ता जीवविश्रान्तिमाश्रिताः तस्मान्मुमुक्षुभिर्नैव मतिर्जीवेशवादयोः कार्या किन्तु ब्रह्मतत्त्वम् निश्चलेन विचार्यताम् अद्वितीयब्रह्मतत्त्वम् न जानन्ति यथा तथा भ्रान्ता एवाखिलास्तेषाम् क्व मुक्तिः क्वेह वा सुखम् उत्तमाधमभावश्चेत्तेषाम् स्यादस्ति तेन किम् स्वप्नस्थराज्यभिक्षाभ्याम् प्रबुद्धः स्पृशते खलु अज्ञाने बुद्धिविलये निद्रासा भण्यते बुधैः विलीनाज्ञानतत्कार्ये मयि निद्रा कथं भवेत् बुद्धेः पूर्णविकासोऽयं जागरः परिकीर्त्यते विकारादिविहीनत्वाज्जागरो मे न विद्यते सूक्ष्मनाडिषु सञ्चारो बुद्धेः स्वप्नः प्रजायते सञ्चारधर्मरहिते मयि स्वप्नो न विद्यते सुषुप्तिकाले सकले विलीने तमसावृते स्वरूपं महदानन्दं भुङ्क्ते विश्वविवर्जितः अविशेषेण सर्वं तु यः पश्यति चिदन्वयात् स एव साक्षाद्विजानीय स शिवः स हरिर्विधिः दीर्घस्वप्नमिदं यत्तद्दीर्घं वा चित्तविभ्रमं दीर्घं वापि मनोराज्यं संसारं दुःखसागरं सुप्तेरुत्थाय सुप्त्यन्तं ब्रह्मैकं प्रविचिन्त्यताम्
आरोपितस्य जगतः प्रविलापनेन चित्तं मदात्मकतया परिकल्पितं नः शत्रून् निहत्य गुरु षट्कगणान् निपातात् गन्धद्विपो भवति केवलमद्वितीयः अद्यास्तमे तु बपुराशशितारमास्ताम् कस्तावतापि मम चिद्बपुषो विशेषः कुम्भे विनश्यति चिरं समवस्थिते वा कुम्भाम्बरस्य न हि कोऽपि विशेषलेशः अहिनिर्लयनी सर्पो निर्मोको जीववर्जितः वल्मीके पतितस्तिष्ठेत् तं सर्पो नाभिमन्यते एवं स्थूलं च सूक्ष्मं च शरीरं नाभिमन्यते प्रत्यज्ञानशिखिध्वस्ते मिथ्याज्ञाने सहेतुके नेति नेतीति रूपत्वादशरीरो भवत्ययम् शास्त्रेण न स्यात् परमार्थदृष्टिः कार्यक्षमं पश्यति चापरोक्षम् प्रारब्धनाशात् प्रतिभाननाश एवं त्रिधा नश्यति चात्ममाया ब्रह्मत्वे योजिते स्वामिन् जीवभावो न गच्छति अद्वैते बोधिते तत्त्वे वासना विनिवर्तते प्रारब्धान्ते देहः निर्मायेति क्षीयते खिल अस्तीत्युक्ते जगत्सर्वं सदरसं ब्रह्म तद्भवेत् भातीत्युक्ते जगत्सर्वं भानं ब्रह्मैव केवलं मरुभूमौ जलं सर्वं मरुभूमात्रमेव तत् जगत्त्रयमिदं सर्वं चिन्मात्रं स्वविचारतः अज्ञानमेव न कुतो जगतः प्रसङ्गो जीवेश देशिकविकल्पकथातिदूरे एकान्तकेवलचिदेकरसस्वभावे ब्रह्मैव केवलमहं परिपूर्णमस्मि बोधचन्द्रमसि पूर्णविग्रहे मोहराहु मुषितात्मतेजसि स्नानदानयजनादिकाः क्रिया मोचनावधि वृथैव तिष्ठते सलिले सैन्धवं यद्वत् साम्यं भवति योगतः तथात्ममनसोरैक्यं समाधिरिति कथ्यते दुर्लभो विषयत्यागो दुर्लभं तत्त्वदर्शनम् दुर्लभा सहजावस्था सद्गुरोः करुणां विना उत्पन्नशक्तिबोधस्य त्यक्तनिःशेषकर्मणः योगिनः सहजावस्था स्वयमेव प्रकाशते रसस्य मनसश्चैव चञ्चलत्वं स्वभावतः रसोबद्धो मनोबद्धम् किं न सिद्ध्यति भूतले मूर्छितो हरति व्याधिं मृतो जीवयति स्वयं बद्धः खेचरतां धत्ते ब्रह्मत्वं रसचेतसि इन्द्रियाणां मनोनाथो मनोनाथस्तु मारुतः मारुतस्य लयो नाथस्तन्नाथं लयमाश्रय निश्चेष्टो निर्विकारश्च लयो जीवति योगिनाम् उच्छिन्न सर्वसङ्कल्पो निःशेषाशेषचेष्टितः स्वावगम्यो लयः कोऽपि मनसां वागगोचरः पुङ्खानुपुङ्खविषये क्षणतत्परोऽपि ब्रह्मावलोकनधियम् न जहाति योगी सङ्गीततालयवाद्यवशं गतापि
मौलिस्थकुम्भ परिरक्षणधीर्नटीव सर्वचिन्तां परित्यज्य सावधानेन चेतसा नाद एवानुसन्धेयो योगसाम्राज्यमिच्छत इति द्वितीयोऽध्यायः अथ तृतीयोऽध्यायः न हि नानास्वरूपं स्यादेकं वस्तु कदाचन तस्मादखण्ड एवास्मि यन्मदन्यन्न किञ्चन दृश्यते श्रूयते यद्यद् ब्रह्मणोऽन्यन्न तद्भवेत् नित्यशुद्धविमुक्तैकमखण्डानन्दमद्वयम् सत्यं ज्ञानमनन्तं यत्परं ब्रह्माहमेव तत् आनन्दरूपोऽहमखण्डबोधः परात्परोऽहं घनचित्प्रकाशः मेघा यथा व्योम न च स्पृशन्ति संसारदुःखानि न मां स्पृशन्ति सर्वं सुखं विद्धि सुदुःखनाशात् सर्वं च सद्रूपमसत्यनाशात् चिद्रूपमेव प्रतिभानयुक्तं तस्मादखण्डं मम रूपमेतत् न हि जनिर्मरणं गमनागमौ न च मलं विमलं न च वेदनम् चिन्मयं हि सकलं विराजते स्फुटतरं परमस्य तु योगिनः सत्यचिद्घनमखण्डमद्वयं सर्वदृश्यरहितं निरामयं यत्पदं विमलमद्वयं शिवं तत्सदाहमिति मौनमाश्रय जन्ममृत्युसुखदुःखवर्जितं जातिनीतिकुलगोत्रदूरगं चिद्विवर्तजगतोऽस्य कारणं तत्सदाहमिति मौनमाश्रय पूर्णमद्वयमखण्डचेतनं विश्वभेदकलनादिवर्जितं अद्वितीयपरसंविदंशकं तत्सदाहमिति मौनमाश्रय केनाप्यवाधितत्वेन त्रिकालेऽप्येकरूपतः विद्यमानत्वमस्त्येतत् सद्रूपत्वं सदा मम निरुपाधिकनित्यं यत् सुप्तौ सर्वसुखात् परं सुखरूपत्वमस्त्येतद् आनन्दत्वं सदा मम दिनकरकिरणैर्हि शार्वरं तमो निविडतरं झटति प्रणाशमेति घनतरभवकारणं तमो यद् हरिदिनकृत्प्रभया न चान्तरेण मम चरणस्मरणेन पूजया च स्वकतमसः परिमुच्यते हि जन्तुः न हि मरणप्रभवप्रणाशहेतुर् मम चरणस्मरणाद्रितेऽस्ति किञ्चित् आदरेण यथास्तौति धनवन्तं धनेच्छया तथा चेद्विश्वकर्तारं को न मुच्येत वन्दनात् आदित्यसन्निधौ लोकश्चेष्टते स्वयमेव तु तथा मत्सन्निधावेव समस्तं चेष्टते जगत् शुक्तिकाया यथा तारं कल्पितं मायया तथा महदादिजगन्मायामयं मय्येव केवलम् चाण्डालदेहे पश्वादिस्थावरे ब्रह्मविग्रहे अन्येषु तारतम्येन स्थितेषु न तथाह्यहम् विनष्टदिग्भ्रमस्यापि यथा पूर्वं विभाति दिक् तथा विज्ञानविध्वस्तं जगन्मे भाति तन्न हि न देहो नेन्द्रियप्राणो न मनो बुद्ध्यहङ्कृति
न चित्तं नैव माया च न च व्योमादिकं जगत् न कर्ता नैव भोक्ता च न च भोजयिता तथा केवलं चित्सदानन्द ब्रह्मैवाहं जनार्दनः जलस्य चलनादेव चञ्चलत्वं यथा रवेः तथा अहंकारसंबंधादेव संसार आत्मनः चित्तमूलं हि संसारस्तत्प्रयत्नेन शोधयेत् हन्त चित्तमहत्तायां कैषा विश्वासता तव क्व धनानि महीपानां ब्रह्मणः क्व जगन्ति वा प्राक्तनानि प्रयातानि गताः सर्गपरम्परः कोटयो ब्रह्मणां याता भूपा नष्टाः परागवत् स चाध्यात्माभिमानोऽपि विदुषो यासुरत्वतः विदुषोऽप्यासुरश्चेत्स्यान्निष्फलं तत्त्वदर्शनम् उत्पाद्यमाना रागाद्या विवेकज्ञानबह्निना यदा तदैव दह्यन्ते कुतस्तेषां प्ररोहणम् यथा सुनिपुणः सम्यक् परदोषे क्षणे रतः तथा चेन्निपुणस्वेषु को न मुच्येत बन्धनात् अनात्मविदमुक्तोऽपि सिद्धिजालानि वाञ्छति द्रव्यमन्त्रक्रियाकाल युक्त्याप्नोति मुनीश्वर नात्मज्ञस्यैष विषय आत्मज्ञो इहात्ममात्रदृक् आत्मनात्मनि संतृप्तो नाविद्यामनुधावति ये केचन जगद्भावास्तान विद्यामयान् विदुः कथं तेषु किलात्मज्ञस्त्यक्तविद्यो निमज्जति द्रव्यमन्त्रक्रियाकालयुक्तयः साधु सिद्धिदाः परमात्मपदप्राप्तौ नोपकुर्वन्ति काश्चन सर्वेच्छा कलना शान्ता वात्मलाभोदयाभिधः स पुनः सिद्धिवाञ्छायां कथमर्हत्य चित्ततः इति तृतीयोऽध्यायः अथ चतुर्थोऽध्यायः अथ हरिभुं भगवन्तं निदाघः पप्रच्छ जीवन्मुक्तिलक्षणम् अनुब्रूहीति तथेति स होवाच सप्तभूमिषु जीवन्मुक्ताश्चत्वारः शुभेच्छा प्रथमा भूमिका भवति विचारणा द्वितीया तनुमानसी तृतीया सत्त्वापत्तिस्तुरीया असंसक्तिः पञ्चमी पदार्थभावना षष्ठी तुरीयगा सप्तमी प्रणवात्मिका भूमिका अकारोकारमकारार्धमात्रात्मिका स्थूलसूक्ष्मबीजसाक्षिभेदेनाकारादयश्चतुर्विधाः तदवस्था जाग्रत्स्वप्नसुषुप्तितुरीयाः अकारस्थूलांशे जाग्रद्विश्वः सूक्ष्मांशे तत्तैजसः बीजांशे तत्प्राज्ञः साक्ष्यंशे तत्तुरीयः उकारस्थूलांशे स्वप्नविश्वः सूक्ष्मांशे तत्तैजसः बीजांशे तत्प्राज्ञः साक्ष्यंशे तत्तुरीयः मकारस्थूलांशे सुषुप्तविश्वः सूक्ष्मांशे तत्तैजसः बीजांशे तत्प्राज्ञः साक्ष्यंशे तत्तुरीयः अर्धमात्रास्थूलांशे तुरीयविश्वः सूक्ष्मांशे तत्तैजसः बीजांशे तत्प्राज्ञः साक्ष्यंशे तुरीयतुरीयः अकारतुरीयांशाः प्रथमद्वितीयतृतीयभूमिकाः उकारतुरीयांशा चतुर्थी भूमिका मकारतुरीयांशा पञ्चमी
अर्धमात्रा तुरीयांशा षष्ठी तदतीता सप्तमी भूमित्रयेषु विहरन् मुमुक्षुर्भवति तुरीय भूम्यां विहरन् ब्रह्मविद् भवति पंचम भूम्यां विहरन् ब्रह्मविद् वरो भवति षष्ठ भूम्यां विहरन् ब्रह्मविद् वरीयान् भवति सप्तम भूम्यां विहरन् ब्रह्मविद् वरिष्ठो भवति तत्रैते श्लोका भवन्ति ज्ञान भूमिः शुभेच्छा स्यात् प्रथमा समुदीरिता विचारणा द्वितीया तु तृतीया तनुमानसा सत्वापत्तिश्चतुर्थी स्यात् ततो संसक्ति नामिका पदार्थ भावना षष्ठी सप्तमी तुर्यगा स्मृता स्थितः किं मूढैवास्मि प्रेक्ष्योऽहं शास्त्रसज्जनैः वैराग्यपूर्णमिच्छेति शुभेच्छेत्युच्यते बुधैः शास्त्रसज्जनसम्पर्क वैराग्याभ्यासपूर्वकं सदाचारप्रवृत्तिर्या प्रोच्यते सा विचारणा विचारणा शुभेच्छाभ्यामिन्द्रियार्थेषु रक्तता यत्र सा तनुतामेति प्रोच्यते तनुमानसि भूमिका त्रितयाभ्यासाच्चित्तेऽर्थ विरतेर्वशात् सत्वात्मनि स्थिते शुद्धे सत्वापत्तिरुदाहृता दशाचतुष्टयाभ्यासादसंसर्गफला तु या रूढसत्त्वचमत्कारा प्रोक्ता संसक्तिनामिका भूमिका पञ्चकाभ्यासात् स्वात्मा रामतया भृशम् आभ्यन्तराणां बाह्यानां पदार्थानामभावनात् परप्रयुक्तेन चिरं प्रत्ययेनावबोधनं पदार्थभावना नाम षष्ठी भवति भूमिका षड्भूमिका चिराभ्यासाद् भेदस्यानुपलम्भनात् यत्स्वभावैकनिष्ठत्वं सा ज्ञेया तुर्यगा गतिः शुभेच्छादित्रयं भूमि भेदाभेदयुतं स्मृतं यथावद्वेदबुध्येदं जगज्जाग्रति दृश्यते अद्वैते स्थैर्यमायाते द्वैते च प्रशमं गते पश्यन्ति स्वप्नवल्लोकं तुर्यभूमि सुयोगतः विच्छिन्नो शरदभ्रांशविलयं प्रबिलीयते सत्वावशेष एवास्ते हि निदाघ दृढीकुरु पञ्चभूमिं समारुह्य सुषुप्तिपदनामिकां शान्ताशेषविशेषांश स्तिष्ठत्यद्वैतमात्रके अन्तर्मुखतया नित्यं बहिर्वृत्तिपरोऽपि सन् परिश्रान्ततया नित्यं निद्रालुरिव लक्ष्यते कुर्वन्नभ्यासमेतस्यां भूम्यां सम्यग् विवासनः सप्तमी गाढसुप्ताख्या क्रमप्राप्ता पुरातनी यत्र नासन्न सद्रूपो नाहं नाप्यनहं कृतिः केवलं क्षीणमनना आस्ते द्वैतेति निर्भयः अन्तःशून्यो बहिःशून्यः शून्यकुम्भ इवाम्बरे अन्तःपूर्णो बहिःपूर्णः पूर्णकुम्भ इवार्णवे मा भव ग्राह्यभावात्मा ग्राहकात्मा च मा भव भावनामखिलां त्यक्त्वा यच्छिष्टं तन्मयो भव दष्टृदर्शनदृश्यानि त्यक्त्वा वासनया सह दर्शनप्रथमाभासमात्मानं केवलं भज यथास्थितमिदं यस्य व्यवहारयतोऽपि च अस्तं गतं स्थितं व्योम सो जीवन्मुक्त उच्यते
नोदेति नास्तमायाति सुखे दुखे मनः प्रभा यथा प्राप्तस्थितिर्यस्य स जीवन्मुक्त उच्यते यो जागर्ति सुषुप्तिस्थो यस्य जाग्रन्न विद्यते यस्य निर्वासनो बोधः स जीवन्मुक्त उच्यते रागद्वेषभयादीनामनुरूपं चरन्नपि योऽन्तर्व्योमवदच्छन्नः स जीवन्मुक्त उच्यते यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते कुर्वतो कुर्वतो वापि स जीवन्मुक्त उच्यते यस्मान्नोद्विजते लोको लोकान्नोद्विजते च यः हर्षामर्षभयोन्मुक्तः स जीवन्मुक्त उच्यते यः समस्तार्थजालेषु व्यवहार्यपि शीतलः परार्थेष्विव पूर्णात्मा स जीवन्मुक्त उच्यते प्रजहाति यदा कामान् सर्वांश्चित्तगतान् मुने मयि सर्वात्मके तुष्टः स जीवन्मुक्त उच्यते चैत्यवर्जितचिन्मात्रे पदे परमपावने अक्षुब्धचित्तो विश्रान्तः स जीवन्मुक्त उच्यते इदं जगदहं सोऽयं दृश्यजातमवास्तवं यस्य चित्तेन स्फुरति स जीवन्मुक्त उच्यते सद्ब्रह्मणि स्थिरे स्फारे पूर्णे विषयवर्जिते आचार्यशास्त्रमार्गेण प्रविश्याशु स्थिरो भव शिवो गुरुः शिवो वेदः शिवदेवः शिवः प्रभुः शिवोऽस्म्यहं शिवः सर्वं शिवदन्यन्न किञ्चन तमेव धीरो विज्ञाय प्रज्ञां कुर्वीत ब्राह्मणः नानुध्यायाद्बहून् शब्दान् वाचो विग्लापनं हि तत् शुको मुक्तो वामदेवोऽपि मुक्त स्ताभ्यां विना मुक्तिभाजो न सन्ति शुकमार्गं येऽनुसरन्ति धीराः सद्यो मुक्तास्ते भवन्तीह लोके वामदेवं येऽनुसरन्ति नित्यं मृत्वा जनित्वा च पुनः पुनस्तत् ते वै लोके क्रममुक्ता भवन्ति योगैः साङ्ख्यै कर्मभिः सत्त्वयुक्तैः शुकश्च वामदेवश्च द्वे श्रुती देवनिर्मिते शुकः विहङ्गमः प्रोक्तो वामदेवः पिपीलिका अतद्व्यावृत्तिरूपेण साक्षाद्विधिमुखेन वा महावाक्यविचारेण साङ्ख्ययोगसमाधिना विदित्वा स्वात्मनोरूपं सम्प्रज्ञातसमाधितः शुकमार्गेण विरजाः प्रयान्ति परमं पदम् यमाद्यासनजायास हठाभ्यासात् पुनः पुनः विघ्नबाहुल्यसञ्जात अणिमादिवशादिह अलब्ध्वापि फलं सम्यक् पुनर्भूत्वा महाकुले पुनर्वासनयैवायं योगाभ्यासं पुनश्चरन् अनेकजन्माभ्यासेन वामदेवेन वैपथा सोऽपि मुक्तिं समाप्नोति तद्विष्णोः परमं पदम् द्वाविमामपि पन्थानौ बहुप्राप्तिकरौ शिवौ सद्यो मुक्तिप्रदश्चैकः क्रममुक्तिप्रदः परः अत्र को मोहः कश्योक एकत्वमनुपश्यतः यस्यानुभवपर्यन्त बुद्धिस्तत्त्वे प्रवर्तते तद्दृष्टिगोचराः सर्वे मुच्यन्ते सर्वपातकैः खेचरा भूचराः सर्वे
ब्रह्म विदृष्टिगोचराः सद्य एव विमुच्यन्ते कोटिजन्मार्जितैरघैः इति चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः अथ हैनम् ऋभुम् भगवन्तम् निदाघः पपर्च योगाभ्यासविधि मनुब्रूहीति तथेति स होवाच पञ्चभूतात्मको देहः पञ्चमण्डलपूरितः काठिन्यम् पृथिवीमेका पानीयम् तद्रवाकृति दीपनम् च भवेत्तेजः प्रचारो वायुलक्षणम् आकाशः सत्त्वतः सर्वम् ज्ञातव्यम् योगमिच्छता षट्शतान्यधिकान्यत्र सहस्राण्येकविंशतिः अहोरात्र बहिःश्वासैर्वायुमण्डलघाततः तत्पृथ्वीमण्डले क्षीणे बलिरायाति देहिनाम् तद्वदापो गणापाये केशाः स्युः पाण्डुराः क्रमात् तेजः क्षये क्षुधा कान्तिर्नश्यते मारुतक्षये बेपथुः सम्भवेन्नित्यम् नाम्भसेनैव जीवति इत्थम् भूतम् क्षयान्नित्यम् जीवितम् भूतधारणम् उड्याणम् कुरुते यस्मादविश्रान्तम् महाखगः उड्डियाणम् तदेव स्यात् तत्र बन्धोऽभिधीयते उड्डियाणो ह्यसौ बन्धो मृत्युमातङ्गकेशरी तस्य मुक्तिस्तनोः कायात् तस्य बन्धो हि दुष्करः अग्नौ तु चालिते कुक्षौ वेदना जायते भृशम् न कार्याक्षुधितेनापि नापि बिण्मूत्रवेगिना हितम् मितम् च भोक्तव्यम् स्तोकम् स्तोकमनेकधा मृदुमध्यममन्त्रेषु क्रमान्मन्त्रम् लयम् हठम् लयमन्त्रहठायोगा योगो ह्यष्टाङ्गसंयुतः यमश्च नियमश्चैव तथा चासनमेव च प्राणायामस्तथा पश्चात् प्रत्याहारस्तथा परम् धारणा च तथा ध्यानम् समाधिश्चाष्टमो भवेत् अहिंसा सत्यमस्तेयम् ब्रह्मचर्यम् दयार्जवम् क्षमा धृतिर्मिताहारः शौचम् चेति यमादश तपः सन्तोषमास्तिक्यम् दानमीश्वरपूजनम् सिद्धान्तश्रवणम् चैव ह्रीर्मतिश्च जपो व्रतम् एते हि नियमा प्रोक्ता दशधैव महामते एकादशासनानि स्युश्चक्रादिमुनिसत्तम चक्रम् पद्मासनम् कूर्मम् मयूरम् कुक्कुटम् तथा वीरासनम् स्वस्तिकम् च भद्रम् सिंहासनम् तथा मुक्तासनम् गोमुखम् च कीर्तितम् योगवित्तमैः सव्योरुदक्षिणे गुल्फे दक्षिणम् दक्षिणेतरे निदध्यादिरिजुकायस्तु चक्रासनमिदम् मतम् पूरकः कुम्भकस्तद्वद् रेचकः पूरकः पुनः प्राणायामः स्वनाडीभिस्तस्मान्नाडीः प्रचक्षते शरीरम् सर्वजन्तूनाम् षण्णवत्यङ्गुलात्मकम् तन्मध्ये पायुदेशात्तु द्व्यङ्गुलात् परतः परम् मेढ्रदेशादधस्तात्तु द्व्यङ्गुलान्मध्यमुच्यते मेढ्रान्नताङ्गुलादूर्ध्वम् नाडीनाम् कन्दमुच्यते चतुरङ्गुलमुत्सेधम् चतुरङ्गुलमायतम् अण्डाकारम् परिवृतम् मेदो मज्जास्थिशोणितैः तत्रैव नाडीचक्रम् तु द्वादशारम् प्रतिष्ठितम्
शरीरं ध्रियते येन वर्तते तत्र कुंडली ब्रह्मरंध्रं सुषुम्नाय वदनेन पिधाय सा अलम्बुषा सुषुम्नायाः कुहूर्नाडी वसत्यसौ अनन्तरारयुग्मे तु वारुणा च यशस्विनी दक्षिणारे सुषुम्नायाः पिंगला वर्तते क्रमात् तदन्तरारयोः पूषा वर्तते च पयश्विनी सुषुम्ना पश्चिमे चारे स्थिता नाडी सरस्वती शंखिनी चैव गांधारी तदनन्तरयोः स्थिते उत्तरे तु सुषुम्नाया इडाख्या निवसत्यसौ अनन्तरं हस्तिजिह्वा ततो विश्वोदरी स्थिता प्रदक्षिणक्रमेणैव चक्रस्यारेषु नाडयः वर्तन्ते द्वादशा इहेता द्वादशा निलबाहकाः पटवत्संस्थिता नाड्यो नानावर्णाः समीरिताः पटमध्यं तु यत्स्थानं नाभिचक्रं तदुच्यते नादाधारा समाख्याता ज्वलन्ती नादरूपिणी पररन्ध्रा सुषुम्ना च चत्वारो रत्नपूरिताः कुण्डल्या पिहितं शश्वद् ब्रह्मरन्ध्रस्य मध्यमम् एवमेतासु नाडीषु धरन्ति दशवायवः एवं नाडीगतिं वायुगतिं ज्ञात्वा विचक्षणः समग्रीव शिरः कायः संवृतास्यः सुनिश्चलः नासाग्रे चैव हृन्मध्ये बिन्दुमध्ये तुरीयकम् श्रवन्तमवृतं पश्येन्नेत्राभ्यां सुसमाहितः अपानं मुकुलीकृत्य पायुमाकृष्य चोन्मुखम् प्रणवेन समुत्थाप्य श्रीबीजेन निवर्तयेत् स्वात्मानं च श्रियं ध्याये दमृताप्लावनं तथा कालवञ्चनमेतद्धि सर्वमुख्यं प्रचक्षते मनसा चिन्तिता कार्यं मनसा येन सिध्यति जलेऽग्निज्वलनच्छाखा पल्लवानि भवन्ति हि नाधन्यं जागतं वाक्यं विपरीता भवेत् क्रिया मार्गे बिन्दुं समावध्य बह्निं प्रज्वाल्य जीवने शोषयित्वा तु सलिलं तेन कायं दृढं भवेत् गुदयोनि समायुक्त आकुञ्च्येत्येककालतः अपानमूर्ध्वगं कृत्वा समानोन्ने नियोजयेत् स्वात्मानं च श्रियं ध्यायेदमृतप्लावनं ततः बलं समारभेद्योगं मध्यमद्वारभागतः भावयेदूर्ध्वगत्यर्थं प्राणापानसुयोगतः एष योगो वरो देहे सिद्धिमार्गप्रकाशकः यथैवापाङ्गतः सेतुः प्रवाहस्य निरोधकः तथा शरीरगाच्छाया ज्ञातव्या योगिभिः सदा सर्वासामेव नाडीनामेष बन्धः प्रकीर्तितः बन्धस्यास्य प्रसादेन स्फुटी भवति देवता एवं चतुष्पथो बन्धो मार्गत्रयनिरोधकः एकं विकासयन्मार्गं येन सिद्धाः सुसङ्गताः उदानमूर्ध्वगं कृत्वा प्राणेन सह वेगतः बन्धोऽयं सर्वनाडीनामूर्ध्वं याति निरोधकः अयं च सम्पुटो योगो मूलबन्धोऽप्ययं मतः बन्धत्रयमनेनैव सिद्धत्यभ्यासयोगतः दिवारात्रमविच्छिन्नं यामे यामे यदा तदा
अनेनाभ्यासयोगेन वायुरभ्यसितो भवेत्। वायावभ्यसिते बह्निः प्रत्यहं वर्धते तनौ, बह्नौ विवर्धमाने तु सुखमन्नादिजीर्यते। अन्नस्य परिपाकेन रसवृद्धिः प्रजायते, रसे वृद्धिं गते नित्यं वर्धन्ते धातवस्तथा। धातूनां वर्धनेनैव प्रबोधो वर्तते तनौ, दह्यन्ते सर्वपापानि जन्मकोट्यर्जितानि च। गुदमेढ्रान्तरालस्थं मूलाधारं त्रिकोणकं, शिवस्य बिन्दुरूपस्य स्थानं तद्धि प्रकाशकम्। यत्र कुण्डलिनी नाम पराशक्तिः प्रतिष्ठिता, यस्मादुत्पद्यते वायुर्यस्माद् बह्निः प्रवर्धते। यस्मादुत्पद्यते बिन्दुर्यस्मान्नादः प्रवर्धते, यस्मादुत्पद्यते हंसो यस्मादुत्पद्यते मनः। मूलाधारादिषट्चक्रं शक्तिस्थानमुदीरितं, कण्ठादुपरि मूर्धान्तं शाम्भवं स्थानमुच्यते। नाडीनामाश्रयः पिण्डो, नाड्यः प्राणस्य चाश्रयः, जीवस्य निलयः प्राणो जीवो हंसस्य चाश्रयः। हंसः शक्तेरधिष्ठानं चराचरमिदं जगत्, निर्विकल्पः प्रसन्नात्मा प्राणायाम समभ्यसेत्। सम्यक् बन्धत्रयस्थोऽपि लक्ष्यलक्षणकारणं, वेद्यं समुद्धरेन्नित्यं सत्यसन्धानमानसः। रेचकं पूरकं चैव कुम्भमध्ये निरोधयेत्, दृश्यमाने परे लक्ष्ये ब्रह्मणि स्वयमाश्रितः। बाह्यस्थविषयं सर्वं रेचकः समुदाहितः, पूरकं शास्त्रविज्ञानं कुम्भकं स्वगतं स्मृतम्। एवमभ्यासचित्तश्चेत् समुक्तो नात्र संशयः, कुम्भकेन समारोप्य कुम्भकेनैव पूरयेत्। कुम्भेन कुम्भयेत् कुम्भं तदन्तस्थः परं शिवं, पुनरास्फालयेद्यद्यत् सुस्थिरं कण्ठमुद्रया। वायूनां गतिमावृत्य धृत्वा पूरककुम्भकौ, समहस्तयुगं भूमौ समं पादयुगं तथा। वेधकक्रमयोगेन चतुष्पीठं तु वायुना, आस्फालयेन्महामेरुं वायुवक्त्रे प्रकोटिभिः। पुटद्वयं समाकृष्य वायुः स्फुरति सत्वरं, सोमसूर्याग्निसम्बन्धाज्जानीयादमृताय वै। मेरुमध्यगता देवाश्चलन्ते मेरुचालनात्, आदौ सञ्जायते क्षिप्रं वेधोऽस्य ब्रह्मग्रन्थितः। ब्रह्मग्रन्थिं ततो भित्त्वा विष्णुग्रन्थिं भिनत्यसौ, विष्णुग्रन्थिं ततो भित्त्वा रुद्रग्रन्थिं भिनत्यसौ, रुद्रग्रन्थिं ततो भित्त्वा छित्त्वा मोहमलं तथा। अनेकजन्मसंस्कार गुरुदेवप्रसादतः, योगाभ्यासात्ततो वेधो जायते तस्य योगिनः। इडापिङ्गलयोर्मध्ये सुषुम्ना नाडीमण्डले, मुद्राबन्धविशेषेण वायुमूर्ध्वं च कारयेत्। ह्रस्वो दहति पापानि दीर्घो मोक्षप्रदायकः। आप्यायनः प्लुतो वापि त्रिविधोच्चारणेन तु, तैलधारामिव छिन्नं दीर्घघण्टानिनादवत्। अवाच्यं प्रणवस्याग्रं यस्तं वेद स वेदवित्,
ह्रस्वं बिन्दुगतं दैर्घ्यं ब्रह्मरन्ध्रगतं प्लुतं द्वादशान्तगतं मन्त्रं प्रसादं मन्त्रसिद्धये सर्वविघ्नहरश्चायं प्रणवः सर्वदोषः आरम्भश्च घटश्चैव पुनः परिचयस्तथा निष्पत्तिश्चेति कथितास्चतस्रस्तस्य भूमिकाः कारणत्रयसम्भूतं बाह्यं कर्म परित्यजन् आन्तरं कर्म कुरुते यत्रारम्भः स उच्यते वायुः पश्चिमतो भेदं कुर्वन्नापूर्य सुस्थिरं यत्र तिष्ठति सा प्रोक्ता घटाख्या भूमिका बुधैः न सजीवो न निर्जीवः काये तिष्ठति निश्चलम् यत्र वायुः स्थिरः खे स्यात् सेयं प्रथमभूमिका यत्रात्मना सृष्टिलयौ जीवन्मुक्तिदशागतः सहजः कुरुते योगं सेयं निष्पत्तिभूमिका इति एतदुपनिषदं योधीते सोऽग्निपूतो भवति स वायुपूतो भवति सुरापानात् पूतो भवति स्वर्णस्तेयात् पूतो भवति स जीवन्मुक्तो भवति तदेतदृचाभ्युक्तं तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं तद्विप्रासो विपन्यवो जागृभांसः समिन्धते विष्णोर्यत्परमं पदमित्युपनिषत् इति पञ्चमोऽध्यायः ॐ सहनाभवतु सहनौ भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिश्शान्तिश्शान्तिः हरिः ॐ तत्सत् इति वराहोपनिषत्समाप्ता श्रीगुरुभ्यो नमः हरिः ॐ